नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषविषये त्रिग्रहयोगचर्चामेव अहं करोमि। अत्र त्रिग्रहयोगविषये च अत्र केन्द्रग्रहाः सोमः चन्द्रः, सोमः इत्यस्य चन्द्रः इत्यर्थः, पुनः सौम्यः सोमपुत्रः सौम्यः, चन्द्रसुतः सौम्यः, पुनः गुरुश्च भवति। येषां त्रिग्रहयोगानां बले जातः पुमान् कीदृशः भविष्यति, कीदृशः नरं एषः योगः जनयति इत्येव अत्र चर्चा। अहं प्रथमतया श्लोकमिमं पठामि, भवन्तः शृण्वन्तु। धनवान् कल्यो वाग्मी तेजस्वी ख्यातिमान् विपुलकीर्तिः बहुपुत्रभ्रातृसुहृत् बुधेन्दुसुरपूजितैर्युक्तैः। युक्तैः इत्युक्ते सहितैः इत्यर्थः। अत्र सहयोगैः जातैः त्रिग्रहैः बुध इंदु सुरपूजितैः। सुरपूजितः इत्यस्य जीवः गुरुः इत्यर्थः, बृहस्पतिः इत्यर्थः, इंदुः चन्द्रः, बुधः इत्यस्य सौम्यः चन्द्रपुत्रः इत्यर्थः। येषां योगे जातः नरः कीदृशः भवति? सः धनवान् भवति, सः धनी भवति, सम्पन्नः भवति इत्यर्थः। स्वस्य कौशलेन बुद्धिशक्त्या सः धनिकः भवति। पुनः सः कल्यः भवति। कल्यः इत्यस्य अरोगवान् इत्यर्थः। सः रोगरहितः भवति, सः अरोगी भवति, अतः अरोगवान् भवति इत्यर्थः। पुनः सः वाग्मी भवति। वाग्मी इत्यस्य प्रशस्ता वाक् अस्य इति वाग्मी। सः वाक्पटुः भवति, सः वक्ता भवति, सुवाक्यः भवति, अस्य वक्तुं शक्यते समीचीनरीत्या। पुनः सः तेजस्वी भवति। तेजः अस्य अस्ति इति तेजस्वी, सः यशस्वी भवति इत्यर्थः। सः तेजोयुक्तः भवति। पुनः सः विपुलकीर्तिः भवति। विपुलकीर्तिः यस्य सः विपुलकीर्तिः, सः कीर्तिसम्पन्नः भवति। अस्य कीर्तिः दिगंधरेषु एव व्याप्यते। अत्र बुधगुरुयोगः दिग्रहयोगः समीचीनरीत्या एव होराचार्येण स्पष्टीकृतः। अत्र चन्द्रश्च अत्र आगच्छति, मनःकारकः चन्द्रः च अत्र बुद्धिकारकः भवति। बुधः बुद्धिपतिः भवति जीवः, मनःकारकः भवति चन्द्रः। अतः अस्य रचनाविषयेषु काव्यविषयेषु च सः अत्युन्नतेषु विराजते। अस्य कीर्तिः दिगंधरेषु एव व्याप्यते च। सः ख्यातिमान् भवति। ख्यातिः अस्य अस्ति इति ख्यातिमान्, सः प्रशस्तः भवति। अस्य कीर्तिः लोकेषु एव व्याप्यते। सः कीर्तिमान् च भवति, ख्यातिमान् भवति, सुकीर्तिमान् च भवति इत्यर्थः। सः बहु पुत्रभातृसुहृत् भवति। अस्य बहु सुहृदः सन्ति, अस्य बहु मित्राणि सन्ति इत्यर्थः। अस्य बहु पुत्राः भवन्ति, सुपुत्राः भवन्ति अस्य जनस्य। पुनः अस्य बहु भ्रातरः भवन्ति। अतः भ्रातृभिः पुत्रैः सुहृद्भिः साकं सः अस्य स्वस्य जीवितं समीचीनरीत्या नेतुं शक्यते अनेन इत्यर्थः। अत्र दिग्रहयोगे सुफलान्येव द्रष्टुं शक्यन्ते। धन्यवादः।